जीवनं मनोहरम्। प्रकृतिः जीवदायिनी आनन्ददायिनी च भवति। तत्र वृक्षलतादयः पक्षिमृगादयश्च परस्परस्नेहेन जीवन्ति। एतदेव जीवनं प्रकृतेः सौन्दर्यं भवति। एतादृशीं प्रकृतिसौन्दर्यवर्णनात्मिकाम् एकां कवितां पठामः। पश्यतु मृदुले मम निलयं सुन्दरमेतं मम निलयं माता तातः सोदरयुगलं पञ्चजना इह निवसन्ति। पश्यतु मामकमुद्यानं विविधसुमान्यपि विलसन्ति अशोकचम्बकमन्दाराणां लसन्ति नूतनकुसुमानि। मधुरं गायति पिकपोतः रुचिरं नृत्यति केकिगणः काकाहंसा कीरकपोता नीडान्येवं रचयन्ति। कुहरे निवसति खलु शशको गृहे च शुनको मार्जारः सन्ततमेवं वयमिह सर्वे सामोदं सखि निवसाम। पश्यतु मृदुले मम निलयं सुन्दरमेतं मम निलयम्।